श्री शिवाय नमः। अथ श्री शिव सहस्त्रनाम स्तोत्रम्। अस्य श्री शिव सहस्त्रनाम स्तोत्र मंत्रस्य नारायण ऋषिः श्री शिवो देवता अनुष्टुप् छन्दः श्री शिवो बीजं गौरी शक्तिः श्री शिव प्रीत्यर्थं जपे विनियोगः। ध्यानम् ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्र अवतंसं रत्नकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमर्गणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रम्। वासुदेव उवाच ततः स प्रयतो भूत्वा ममतात् युधिष्ठिर प्राञ्जलिः प्राह विप्रेषीर्नाम संग्रहम् आदितः। उपमन्युरु उवाच ब्रह्म प्रोक्तैर्ऋषिर्प्रोक्तैर्वेद वेदांग संभवे सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितः सत्यः सिद्धः सर्वार्थ साधकः ऋषिणा तण्डिना भक्तया कृतैर्वेद कृतात्मना यथोक्तः साधुभिः ख्यातैर्मुनिभिः तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्गयं सर्वभूतहितं शुभम् श्रुतेः सर्वत्र जगति ब्रह्मलोकवतारितेः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तं सनातनं वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वर्येणं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्राविष्यामि यत् तत् ब्रह्म सनातनं न शक्यं विस्तरात् कृतस्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतेनामपि वर्षशतैरपि यस्यादिर्मध्यम् अन्तं च सुरैरपि न गम्यते कस्तस्य शक्नुयाद् वक्तुं गुणान् कात्सर्येण माधव किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरं शक्तितश्चरितं वक्ष्ये प्रसादात् सत्तस्य धीमतः अप्राप्य तु ततो अनुज्ञां न शक्यः स्तोतुम् ईश्वरः यदा तेनभिरनुज्ञातः स्तुतो वै स तदा मया अनादिनिधनस्याहं जगत् योनेर्महात्मनः नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना दशनां सहस्राणि यान्याः प्रपितामह तानि निर्मध्य मनसा ददनोघ्रतमिवोद्धृतं गिरेः सारं यथा हेमं पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत् सारमुद्धृतं सर्वपाप अपहमिदं चतुर्वेद समन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं च वृक्षोग्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धान्नास्तिकाय च न श्रद्धानरूपाय नास्तिकाय अजितात्मने यश्च अभिसूयते देवं कारणात्मानमीश्वरं स कृष्ण नरकं याति सह पूर्वैः सहात्मजः इदं ध्यानमिदं योगमिदं ध्येयं मनम् उत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदम् उत्तमं यं ज्ञात्वा अन्तकाले अपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणम् इदम् उत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामह सर्वस्त्वानां राजत्वे दिव्यानां संकल्पयत् तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्य अमर पूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजो अवतारितः यतस्तण्डिः पुरा प्रापतेन तण्डिकृतो अभवत् स्वर्गाच्चैवात्र भूर्लोकं तण्डिना
काले अवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदश्ये महाबाहो स्तवानाममुत्तमं स्तवं ब्रह्मणामपि यत् ब्रह्म पराणामपि यत् परं तेजसामपि यतः तेजस्तं तपसामपि यत् तपः शान्तानामपि यः शान्त्यो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यत् ऋषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणं यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्य अमित तेजसः अष्टोत्तरसहस्रं तो नाम्नां सर्वस्य मे शृणु यत् श्रुत्वा मनुजव्याघ्र सर्वान् कामान् वाप्यसि। स्तोत्रम्। स्थिरस्थाणु प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटे चर्मे शिखण्डे च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभु प्रवर्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः शमशानवासी भगवान् खचरो गोचरो अर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्त वेश प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालो अंतर्हितात्मा प्रसादो हयगर्दभिः पवित्रं च महाश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधि सहस्राक्षो विशालाक्षः सोमो नक्षत्र साधकः चंद्रः सूर्यः शनिः केतुर्ग्रहो ग्रह प्रतीरवरः अत्रिरत्या नमस्कर्ता मृगबाण अर्पणो अनघः महातपा घोरतपा अदीनो दीन साधकः संवत्सर करो मंत्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेतः सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्तव निमिषो नीलकंठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो अबलो गणः गणकर्ता गणपतिर्दिग्वासः काम एव च मंत्रवित् परमो मंत्रः सर्वभावकरो हरः कमंडलो धरो धन्वी बाणहस्तः कपालवान् अशनि शतग्नि खड्गी पट्टिशी च अयुधि महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधि ऊष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थ कृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दिपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटी चीर्वासाश्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तं चरस्तिग्म मन्युः सुवर्चसः गजहा दैत्यः कालो लोकधाता गुणाकरः सिंह शार्दूल रूपश्च आर्द्रचर्माम्बराव्रतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुर अमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो है अतीन्द्रितः अदर्शनो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजो अपहारी बलहा मुदितो अर्थो अजितो अवरः गंभीर घोषो गंभीरो गंभीर बलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्ण स्थितिर्विभुः सुतीक्ष्ण दशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयोगा पीडवाहनः तीक्ष्ण
तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुताशन् सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखे मुण्डे जटे ज्वाले मूर्तिजो मूर्धगो बले वेणवे पणवे ताले खले कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो अगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगो अमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी स्तुतस्तथा सर्वतोर्निनादी च सर्वात्योद्य परिग्रह व्यालरूपो गुहावासी गुहो माली तरंगवित् त्रिदशस्त्रिकाल धृक्कर्म सर्वबन्ध विमोचनः बन्धुस्त्वस्तुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो अमरः हैमो हेम करो अयज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रह कर्ता सर्पचेर्निवासनः मुख्यो अमुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति है अवशः खगः रौद्ररूपो असुरादित्यो बहुरश्मिः सुवर्चसे वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो अकरः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो है अश्वत्थो अर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपुणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवान्पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्बन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पतयो वाजसनो नित्यम् आश्रम पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिंगश्च चारुलिंगस्तथैव च लिंगाध्यक्षः सुराध्यक्षो योगाध्यक्षो योगावः बीजाध्यक्षो बीजकर्ता अध्यात्म अनुगतो बलः इतिहासः सकल्पश्च गौतमो अथ निशाकरः दम्भो है अदम्भो वैदम्भो वश्यो वश्करः कलिः लोककर्ता पशुपतिर्महाकर्ता है अनौषधः अक्षरं परमं ब्रह्म बलवच्छ्रक एव च नीतिर्है अनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो अथ त्वमित्रजित् वेदकारो मंत्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शंकरो नित्यं वर्चस्वी धूमकेतनः नीलस्तथांगलुब्धश्च शोभनो निरवग्रह स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघुः उत्संगश्च महांगश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बोर्महाग्रीवः शमशानभाग महावक्षा महोरस्को हे अंतरात्मा मृगालयः लंबनो लंबितोष्ठश्च महामायः पयोनिधि महादंतो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकोशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहो अस्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली
मेरुधाम च देवाधिपतिरेव च अथर्वशीर्षः सामसऋक्सहस्रमिति क्षणः यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्मतिर्वरः विशालशाखस्ताम्रोष्ठो है अम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परो अपरः गन्धर्वो है अदितिस्ताक्षर्यः सुविज्ञेयः सुशारदः परशुधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो है अनिंदितः सर्वांगरूपो मायावी सुहृदो है अनिलो अनलः बंधनो बंधकर्ता च सुबंधन विमोचनः सयज्ञारिः सकामारीर्महादंष्ट्रो महायुधः बहुधा निंदितः शर्वः शंकरः शंकरो अधनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुधन्यो अनिलाभश्च चेकितानो हविस्तथा अजयकपाच्च कापाली त्रिशंक गुर्जितः शिवः धन्वन्तरीर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरर्यमा सविता रविः उष्णुङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्ण विभावी च सर्वकामगुणावः पद्मनाभो महागर्भश्च चन्द्रवक्त्रो अनिलो अनलः बलवांश्च उपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सत् असत् सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंशयः कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुर्लोलश्च महोषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरण उत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रम् अनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो है अश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालीर्गोपतिर्ग्रामो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारीर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः महागीतो महानृत्यो है अप्सरो गणसेवितः महाकेतोर्महाधातुरनेकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवसुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवो अथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समानमायो असमानमायस्तीर्थदेवो महारथः निर्जीवो जीवनो मंत्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विशालो है अमृतो व्यक्तस्तपोनिधि
आरोहणो अधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो अवधः न्याय निर्वपणः पादः पंडितो है अचलोपमः बहुमालो महामालः शशिहर सुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विष्णांगो मणिविद्धो जटाधरः विन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसङ्घननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृत् ब्रह्मी ब्रह्मविद् ब्राह्मणो गतिः अनन्तरूपो अनेकात्मा तिग्मतेजः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातन् रन्हा मनोजवः चंदनी पद्मनलाग्रह सुरभ्य उत्तरणो नरः कर्णिकार महास्त्रग्वे नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी धृधुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपाशर्वमुखस्त्रयक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यऋषिर्वसुरादित्यो विवस्वान् सविता अमृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठा लवा मात्रा मुहूर्ताः क्षपः क्षणः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सत् असत् व्यक्तम् अव्यक्तं पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टुपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवसुर्विनिर्माता देवसुर्परायणः देवसुर्गुरुर्देवो देवसुर्नमस्कृतः देवसुर्महामात्रो देवसुर्गणाश्रयः देवसुर्गणाध्यक्षो देवसुर्गणग्रणिः देवातिदेवो देवर्षिर्देवसुर्वरप्रदः देवसुरेश्वरो विश्वो देवसुर्महेश्वरः सर्वदेवमयो अचिन्तयो देवतात्मा आत्मसंभवः उद्भित्त त्रिविक्रमो वैद्यो विरजो नीरजो अमरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरऋषभः विबुधो अग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो अव्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः श्रृंगी श्रृंगप्रियो बभ्रो राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परमं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत्। नारायण। फलश्रुति यथा प्रधानं भगवानिति भक्तया स्तुतो मया यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नृषयः स्तोतव्यम् अर्चयं वन्द्यं च कः स्तोष्यति जगत्पतिं भक्तया त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभु ततोऽभियनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धने नित्ययुक्तः शुचिर्भक्तः प्राप्नुयोतात्मनाम् आत्मना
एतद्धि परमं ब्रह्मधिगच्छति। ऋषयश्चैव देवाश्च स्तुवन्ति तेन तत्परं। स्तूयमानो महादेव स्तुष्यते नियतात्मभिः। भक्तनुकम्पी भगवान् आत्मसंस्था करो विभु। तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धानाश्च बहुभिर्जन्मभिः स्तवेः। भक्तया है अनन्यम ईशानं परमं देवं सनातनं। कर्मणा मनसा वाचा भावेन अमित तेजसः। शयाना जाग्रमाणाश्च वज्रन्नुपविशनस्तथा उन्मिषन् निमिषंश्चैव चिन्तयन्तः पुनः पुनः। शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवं। स्तुवन्तः स्तूयमानाश्च तुष्यन्ति च रमन्ति च। जन्मकोटिसहस्रेषु नाना संसारयोनिषु जन्तोर्विगत पापस्य भवे भक्तिः प्रजायते। उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः। भाविनः कारणे च अस्य सर्वयुक्तस्य सर्वथा। एतद् देवेषु दुष्प्रापं मनुष्येषु न लभ्यते। निर्विघ्ना निश्चला रुद्रेर्भक्तिरविचारिणी। तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम्। येन यान्ति परां सिद्धिं तद्भावगतचेतसः। ये सर्वभाव अनुगतः प्रपद्यन्ते महेश्वरं। प्रपन्नवत्सलो देवः संसारात् तान् समुद्धरेत्। एवमन्ये विकुर्वन्ति देवाः संसारमोचनं। मनुष्याणाममृते देवं न अन्या शक्तिस्तपोबलम्। इति तेनेन्द्रकल्पेन भगवान् सत् असत्पतिः कृत्तिवासः स्तुतः कृष्णतण्डिना शुभबुद्धिना। स्तवमेतं भगवतो ब्रह्मा स्वयं धारयत्। गीयते च स बुद्धयेत ब्रह्मा शंकर सन्निधौ। इदं पुण्यं पवित्रं च सर्वदा पापनाशनं। योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा। एवमेतत् पठन्ते य एकभक्तया तु शङ्करं। या गतिः साङ्ख्ययोगानां व्रजन्ति एतां गतिं तदा। स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ। अब्धिमेकं चरेत् भक्तः प्राप्नुयात् दीप्सितं फलम्। स्वर्गम् आरोग्यम् आयुष्यं धन्यं वेदेन संवितं। नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसः। पिशाचा यातु धाना वा गुह्यका भुजगा अपि। यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः। अभग्नयोगो वर्षं तु सो अश्वमेध फलं लभेत। इति श्री महाभारते अनुशासन पर्वणि श्री शिव सहस्त्रनाम स्तोत्रम संपूर्णम। श्री शिवाय नमः। श्री भवान्यै नमः। नारायण अर्पणम्।